अपकारः अपि उपकाराय। पूर्वं देवगिरिनामकं राज्यं हेमशङ्करः नाम राजा पालयति स्म। सः समर्थः शासकः आसीत्। बह्वीषु कलासु निष्णातः आसीत्। सः श्रेष्ठकलाकाराणां संरक्षकः अपि आसीत् सः। अतः एव तदीया कलापोषणकीर्तिः सर्वेषु देशेषु प्रसृता आसीत्। राजा प्रतिवर्षं राज्ञया सह गत्वा कस्मिंश्चित् सुन्दरे प्राकृतिकपरिसरे कानिचन दिनानि वसति स्म। ततः नवोल्लासं प्राप्य प्रत्यागत्य यथा पूर्वं राजकार्येषु निरतः भवति स्म। एकदा सः एतादृशविहारार्थं शरदृतौ अरुणाचलप्रदेशं गतवान्। पर्वतप्रदेशे तस्मिन् अपूर्वं सौन्दर्यं निहितम् आसीत्। आकाशचुम्बिनः उन्नताः वृक्षाः मन्दमारुतकारणतः शिरः कम्पयन्तः इव दृश्यन्ते स्म। विविधवर्णीयानि पुष्पाणि तत्र तत्र इन्द्रधनुः सृजन्ति स्म इव। तत्रत्याः पक्षिणः स्वच्छन्दविहारेण परिसरशोभां वर्धयन्ति स्म। राजा हेमशङ्करः एतत् अपूर्वं सौन्दर्यं दृष्ट्वा सकृत् चिन्तितवान् यत् अत्रैव सदा वासः करणीयः इति। किन्तु राजकार्यं तम् आह्वयति स्म। अतः सः राजधानीं प्रति गतवान्। राजास्थाने स्थितस्य चपलशर्मणः सूचनायाः अनुगुणम् एव राजा अरुणाचलप्रदेशं गतवान् आसीत्। अतः ततः प्रत्यागतः राजा चपलशर्मणे 100 सुवर्णनाणकानि पुरस्काररूपेण दत्तवान्। चपलशर्मा चतुरोष्टिपटुः आसीत्। अतः एव तस्मिन् विशेषादरः आसीत् महाराजस्य। चपलशर्मा अरुणाचलप्रदेशीयः। उद्योगम् अन्विष्य आगतः सः देवगिरिराजास्थाने आश्रयं प्राप्तवान् आसीत्। जन्मभूमेः विषये तस्य विशेषादरः आसीत्। राजा अपि मम जन्मभूमेः सौन्दर्यस्य आस्वादनं करोतु इति उद्देशेन सः राजानम् अरुणाचलदर्शनार्थं प्रेरितवान् आसीत्। राजा तु अरुणाचलप्रदेशस्य सौन्दर्येण वशीकृतः आसीत्। अतः सः एकैकस्यापि पुरतः तत्प्रदेशीयं सौन्दर्यातिशयम् उपवर्णयति स्म। अतः बहवः तत्र गत्वा तस्य प्रदेशस्य सौन्दर्यम् आस्वाद्य आगताः। अरुणाचलप्रदेशस्य विषये वार्तालापं कुर्वन् कदाचित् चपलशर्मा अवदत्, तस्य प्रदेशस्य सौन्दर्यस्य दर्शनमात्रेण कविता स्फुरितः उद्गच्छति इति। तदा राजा अवदत्, युक्तम् एव उक्तं भवता। अरुणाचलस्य दर्शनात् उद्गताः भावाः मया लिखिताः। तत् पठित्वा राज्ञी उक्तवती यत् उत्कृष्टकविता अस्ति एषा इति। तया अपि तत्रत्य रम्यताम् अधिकृत्य काश्चन कविताः लिखिताः इति। महाराज, भवान् जन्मना कविः। अपूर्वसौन्दर्यस्य दर्शनस्य अनन्तरं कस्य वा कवेः काव्यरचनास्फूर्तिः न उद्गच्छेत्। अकवौ अपि सा स्फूर्तिः उद्गच्छेत् एव। भवान् तु श्रेष्ठः कविः। यथा भवति तथा अन्येषु अपि तत्रत्य सौन्दर्यस्य दर्शनात् काव्यरसः उद्गतः स्यात् एव। अतः अरुणाचलम् अधिकृत्य एकां काव्यगोष्ठीम् आयोज्य श्रेष्ठः कविः कुतो वा न पुरस्करणीयः भवता इति असूचयत् चपलशर्मा। वस्तुतः चपलशर्मणि अपि काव्यरचनाप्रवृत्तिः आसीत्। यदि एतादृशी गोष्ठी प्रवर्तेत तर्हि तस्याम् अहं मम कवितां श्रावयित्वा श्रेष्ठकवित्वेन पुरस्कृतः भवेयम् इति इच्छा तस्मिन् सुप्तरूपेण आसीत्। अतः एव
काव्यगोष्ठ्याः आयोजनस्य प्रस्तावः उपस्थापितः आसीत् तेन। चपलशर्मा कदाचित् स्वकविताम् आस्थानकवये चतुरमतये दर्शितवान् आसीत्। ताः पठित्वा चतुरमतिः उक्तवान् आसीत्, भवतः कवितासु काव्यगुणाः विरलाः। एतादृशी कविताः श्रुत्वा जनाः भवतः उपहासं कुर्युः। इदानीं राज्ञः अनुग्रहः भवति अस्ति। चतुरोक्तिकारणतः जनाः अपि भवति आदरं प्रकटयन्ति। यदि ते भवतः काव्यं शृणुयुः तर्हि भवती स्थितः आदरः न्यूनः भवेत् इति। एतत् असूयाजनितं वचनम् इति भावितवान् चपलशर्मा। मदीयं काव्यम् उच्चस्तरीयम् एव इति दृढतया भावयति स्म सः। अतः सः स्वकविताश्रावणार्थम् अवकाशं प्रतीक्षमाणः आसीत्। अरुणाचलं दृष्ट्वा आगतवतां कृते काव्यगोष्ठी आयोजिता। तस्यां नवकवयः एव भागं ग्रहीतुम् अर्हन्ति, न तु प्राचीनकवयः इति नियमः कृतः आसीत्। यस्य काव्यं श्रेष्ठं भवति तस्मै सहस्रं सुवर्णनाणकानि दीयन्ते इति राज्ञा उद्घोषितम् आसीत्। प्राचीनकविभिः सह स्पर्धा करणीया नास्ति इत्यतः नवकवयः बहवः एतस्यां काव्यगोष्ठ्यां सोत्साहं भागं गृहीतवन्तः। श्रोतारः अपि नवकवीनां काव्यस्य श्रवणे उत्साहं दर्शितवन्तः। राजा आस्थानकविं चतुरमतिं निर्णायकं कृतवान्। तदा चपलशर्मा राजानम् उद्दिश्य अवदत्, चतुरमतिः प्राचीनः कविः, महापण्डितः, उन्नतस्तरीयाश्च। नवकवीनां रुचिः विषयादयः च कदाचित् चतुरमतिवर्याय नारोचेरन्। भवान् तु स्वयं कविः अस्ति। अरुणाचलस्य सौन्दर्यं स्वयं दृष्टम् अपि अस्ति भवता। अतः श्रेष्ठकवेः चयनं भवता एव क्रियते चेत् वरम् इति। चतुरमतिः एवं प्रस्तावं ससन्तोषम् अङ्गीकृतवान्। राजा क्षणकालं चिन्तनं कृत्वा वदत्, काव्यानां गुणदोषादिकविमर्शनं कृत्वा चतुरमतिः प्राथमिकनिर्णयं करोतु। अन्ते श्रेष्ठः कविः कः इति अहम् एव निर्णेष्यामि इति। एतत् सर्वैः अङ्गीकृतम्। ततः काव्यगोष्ठ्याम् अनेके कवयः अरुणाचलसौन्दर्यं वर्णयन्तः काव्यं श्रावितवन्तः। चपलशर्मापि स्वकवितां श्रावितवान्। श्रोतारः सर्वेषां काव्यानि श्रुत्वा हर्षेण करताडनं कृतवन्तः, प्रोत्साहितवन्तः। गोष्ठ्याः अन्ते चतुरमतिः अवदत्, महाराज, मम एकं निवेदनम् अस्ति। वयं सामान्यानाम् अपि कवीनाम् असाधारणकविताः श्रुतवन्तः। सर्वे श्रोतारः सोत्साहं काव्यरसम् आस्वादितवन्तः। एतस्मात् एतावत्तु स्पष्टं यत् अरुणाचलवायुः एव काव्यप्रेरकः अस्ति। तं यः सकृत् सेवते सः निश्चयेन कविः भविष्यति इति। तादृशे परिसरे यः जन्म प्राप्तवान्, यश्च तत्रत्यं वायुं दीर्घकालं सेवितवान्, तस्य नाडीषु काव्यरसमयम् एव रक्तं प्रवहति। अतः तत्र जातः जनः प्राचीनकवित्वेन परिगणनीयः भवति। तस्य काव्यं श्रेष्ठं स्यात् चेदपि पूर्वघोषितानां नियमानाम् अनुगुणं तम् एतस्यां स्पर्धायाम् अनधिकारिणं भावयामः चेत् वरम् इति। अरुणाचले जन्म प्राप्तवान् चपलशर्मा एकः एव। राजा चतुरमतेः चातुर्यं मनसा श्लाघमानः मन्दहासपूर्वकम् एतं प्रस्तावं पुरस्कृतवान्। ततः श्रेष्ठः कविः चितः। तस्मै 10,000 सुवर्णनाणकानि दत्तानि। अन्येभ्यः उत्तमकवितारचयितृभ्यः कविभ्यः अपि प्रोत्साहकपारितोषिकाणि दत्तानि। चतुर्मतिः
ईर्ष्याकारणतः एव उपायेन मां स्पर्धायाम् अनर्हं घोषितवान्। राजानं वस्तुस्थितिं निवेद्य यथा योग्यं दण्डनीयः सः इति चिन्तितवान् चपलशर्मा। अत्रान्तरे राजा एव वार्तां प्रेषितवान्, भवताहं द्रष्टव्यः इति। चपलशर्मा राजानं दृष्टवान्। तदा राजा अवदत्, भवता चतुरोक्तिभिः मां सदा तोषयन् भवति इत्यतः अहं भवद्विषये सन्तुष्टः अस्मि। मम प्रियः अपि अस्ति भवान्। भवती स्थितां प्रीतिम् अवलम्ब्य अहं किञ्चित् वक्तुम् इच्छामि। सुगन्धतैलस्य लेपनतः किञ्चित् कालं शरीरे सौगन्ध्यं भवति। वृक्षात् लतातः वा दूरं गतं पुष्पम् अपि किञ्चित् कालं परिमलं दातुम् अर्हति। अरुणाचलं दृष्ट्वा आगतानां विषये अयम् एव अंशः अन्वितः भवति। ये अरुणाचलं सद्यः काले दृष्ट्वा आगताः तेषां कवितासु तत्रत्यस्य परिसरस्य सौगन्ध्यं प्राधान्येन दृश्यते स्म। भवान् तु यद्यपि तत्रैव जातः तत्रैव च प्रवृद्धः तदापि दीर्घकालं यावत् भवतः समर्पकः नास्ति इति कारणतः भवतः कवितासु तत्रत्यः गन्धः रसः वा न दृश्यते स्म। यदि भवते पुरस्कारः दत्तः स्यात् तर्हि मया पक्षपातः आचरितः स्यात्। जनाः मम पक्षपातपूर्णनिर्णयं निन्दितवन्तः स्युः अपि। अहं पक्षपातं न आचरामि, अतः भवान् पुरस्कारं प्राप्तुं न अर्हति। ततः भवतः अपमाननं स्यात्, भवतः गौरवं च विनष्टं स्यात् इति चतुरमतिः जानाति स्म। भवते एव श्रेष्ठकविपारितोषकं दातव्यम् इति मम प्रबला इच्छा आसीत्, किन्तु भवतः कवितायाः स्तरः तु नितरां निम्नः दृष्टः। अहं तु किंकर्तव्यतामूढः संवृत्तः। चतुरमतिः उपायेन व्यवहरन् भवतः अपमाननावकाशं निवार्य माम् अपि धर्मसङ्कटात् उद्धृतवान्। विवेकी भवान् एतत् सर्वम् अवगतवान् इति अहं भावये इति। चतुरमतेः व्यवहारस्य आन्तर्यं राज्ञः मुखात् श्रुत्वा चपलशर्मा अवगतवान् यत् चतुरमतिना न अपकृतं, प्रत्युत नितराम् उपकृतम् इति। कथा समाप्ता।